श्री वेंकटेश्वर अष्टोत्तर शतनाम श्रीवेङ्कटेश्वर अष्टोत्तरशतनामस्तोत्रम् श्रीवेङ्कटेशः श्रीनिवासो लक्ष्मीपतिरनामयः अमृतांशो जगद्वन्द्यो गोविन्दः शाश्वतः प्रभुः शेषाद्रिनयो देवः केशवो मधुसूदनः अमृतो माधवः कृष्णः श्रीहरिर्ज्ञानपञ्जरः श्रीवत्सवक्षा सर्वेषो गोपालः पुरुषोत्तमः गोपीश्वरः परञ्ज्योतिर्वैकुण्ठपतिरव्ययः सुधातनुर्यादवेन्द्रो नित्ययौवनरूपवान् चतुर्वेदात्मको विष्णुरच्युतः पद्मिनिप्रियः धरापतिः सुरपतिर्निर्मलो देवपूजितः चतुर्भुजश्चक्रधरा स्त्रीधामा त्रिगुणाश्रयः निर्विकल्पो निष्कळङ्को निरन्तरो निरञ्जनः निराभासो नित्यतृप्तो निर्गुणो निरुपद्रवः गधाधरः शाङ्घपानिर्नन्दकी शङ्खधारकः अनेकमूर्तिर्व्यक्तः कटिहस्तो वरप्रदः अनेकात्मादीनबन्धो रार्तालोकाभयप्रदः आकाशराजवरदो योगिहृत्पद्ममन्दिरः दामोदरो जगत्पालः पापघ्नो भक्तवत्सलः त्रिविक्रमशिंशुमारो जटामकुटशोभितः शङ्खमद्योल्लसन्मुञ्जकिङ्किण्याड्यकरण्डकः नीलमेघश्यामतनुर्बिल्वप्पत्रार्चनप्रियः जगद्वापी जगत्कर्ता जगत्साक्षी जगत्पतिः चिन्तितार्थप्रदो जिष्णुर्दशार्हो दशरूपवान् देवकीनन्दनः जनार्दनः कन्याश्रवणतारेज्यः पीताम्बरधरो नगः पद्मनाभो, मृगयासक्तमानसः अश्वारूढः खड्गदारी धनार्जनसमुत्सुकः घनसारलसन्मद्यकस्तूरीतिलकोज्ज्वलः सचिदानन्दरूपश्च जगन्मङ्गलदायकः यज्ञरूपो यज्ञभोक्ता चिन्मयः श्रीमान् श्रीमान्दोर्दण्डविक्रमः परात्परः परब्रह्म श्रीविर्भुर्जगदीश्वरः एवं श्रीवेङ्कटेशस्य नाम्नाम् अष्टोत्तरशतम् पठतां शृण्वतां भक्त्या सर्वाभीष्टप्रदं शुभम् त्रिसन्ध्यं यः पठेन् नित्यं सर्वान् कामान् अवाप्नुयात् इति श्रीब्रह्माण्डपुराणे श्रीवेङ्कटेश्वराष्ठोत्तरशतनामस्तोत्रम्